संतु पूर्णं सिंधु मनोरथ शत्रुभ्यो भयनाशोस्तु मित्राणामित्यस्तव श्रीर्वच्चमायुष्यमारोग्यं आविदानं मह्यते धान्यं धनं वसुं बहुपुण्यलाभं शतसंवत्सरं दीर्घमायुः तदास्तु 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 आयुर्द्रोणस्ते श्रियो दशरथे शत्रुक्षयो राघवे ऐश्वर्यं नहुषे गतिस्सा भवने मानं चतुर्योधने तदास्तु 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 शान्तं नरे फलं मलधरे सत्यं च कुन्तीसुते विज्ञानं विदुरे भवन्तु परिधर्मीतिं च नारायणे तदास्तु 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 लक्ष्मी अरुन्धती चैव कृतां संस्कृतेन गा असितो वैवलस्यैव विश्वामित्रस्तदान्विराः तदास्तु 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 स्वस्तिभ्यः प्रयच्छन्तु कार्तिकेयस्य शतकः विवस्वान् भगवान् स्वस्ति करोत्तम सर्वसः तदास्तु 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 ब्रह्मणि चैव गायत्री सावित्री श्रीरुमास्ति अरुन्धती अनसूया च तव सन्तु फलप्रदाः तदास्तु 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 ब्रह्मविष्णुश्च रुद्रश्च सूर्यादि सकला ग्रहाः सौभाग्यन्ते प्रयच्छन्तु वेदमन्त्राश्च कल्पकाः तदास्तु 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 ओम विवेकसंहितां प्रज्ञां दूरदृष्टिस्तदैव च चारित्र्यं सर्वदा दर्शं वेदमाता प्रयस्यतु तदास्तु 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 ब्रह्मवद्य समासिद्धं सात्वादिभैतः विश्वासं देवमाता ददातु ते तदास्तु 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 श्रेष्ठ कर्तव्य निष्ठाते प्रतिभामुष्टमानसाम् उदारात्मीतां तुभ्यं विश्वमाता प्रयस्यतु तदास्तु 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 शालीन चान्त सौन्दर्यं स्नेह सौजन्य मिश्रितं ध्रुवं धैर्यं च सन्तोषं देव्या तुभ्यं सरस्वती तदास्तु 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 स्वास्थं मन्युमनारसं सोत्साहं च पराक्रमं साहसं शौर्य सम्पन्नं महाकाली प्रवर्धताम् तदास्तु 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 वैभवं ममतां नूनं मैत्री विस्तारमेव च सुचितां समतां तुभ्यं विश्वमाता प्रयच्छतु तदास्तु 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 स्वस्तिस्तु ते कुशलमस्तु चिरायुरस्तु उत्साह शौर्य धन धान्य समृद्धिरस्तु ऐश्वर्यमस्तु फलमस्तु रिपोक्षयोस्तु वंशे सदैव भवितां भक्तिरस्तु